श्रीमन्नारायणीयं तोम्बै त्दव दशकं महिमा विष्णोर्वीर्याणि को वा कथयतु धरणेः कश्च रेणून्मिमीते यस्यैवाङ्घ्रित्रयीणा त्रिजगदभिमितं मोदते पूर्णसम्पत् योऽसौ विश्वानि धत्ते प्रियमिह परमं धाम तस्याभियां त्वद्भक्ताय त्रमाद्यन्तः अमृतरसमरन्दस्य यत्र प्रवाहः आद्याय शेषकर्त्रे प्रतिनिमिष नवीनाय विभूतेः भक्तात्मा विष्णवेयः प्रतिशति अविरादीनि यज्ञार्चनादौ कृष्णाद्यं जन्म यो वा महदिह महतो वर्णयेत् सोऽयमेव प्रीतपूर्णो यशोऽपिः त्वरितमभिसरेत् प्राप्यमं ते पदं ते एस्तोतारह स्तोतारः कवीन्द्रास्तमिह खलु यथा चेतयद्धे तथैव व्यक्तं वेदस्य सारं प्रणुवत जननोपातलीलाकथाभिः जानन्तश्चास्य नामान्यखिलसुखकराणीति सङ्केतयद्धं हे विष्णोकेतनाद्यैस्तव खलु महतस्तत्त्वबोधं भजेयम् विष्णुः कर्माणि सम्पश्यत मनसि सदा यैः स यानेन्द्रस्यैष भृत्यः प्रियसख इव च व्यातनोत्क्षेमकारी वीक्षन्ते योगसिद्धाः परपदमनिशं यस्य सम्यक् प्रकाशं जागरूकाः कृतबहुनुतयो यच्च निर्भासयन्ते नो जातो जायमानोऽपि च समधिगतस्त्वन्महिम्नोऽवसानं देवश्रेयां से विद्वान् प्रतिमुहुरपि ते नामशंसामि विष्णुं तं त्वां संस्तौमि नानाविधनुतिवचनैरस्य लोकत्रयस्याप्यूर्ध्वं विभ्राजमाने विरचितवसतिं तत्र वैकुण्ठलोके आपसृष्ट्यादिजन्याः प्रथममयि विभो गर्भदेशे दधुस्त्वां यत्र त्वय्येव जीव जलशयनहरे सङ्गता ऐक्यमापन् तस्याजस्य प्रभोते विनिहितमभवत् पद्ममेकं हि नाभौ यत्किलाहुः कनकधरणिभृत्कर्णिकं लोकरूपं हे लोकाविष्णुरेतद्भुवनमजनयत्तन्न जानीथ जानीथयूयं। युष्माकं ह्यन्तरस्तं किमपि तदपरं विद्यते विष्णुरूपं निहारप्रक्यमाया परिवृतमनसो मोहिता नामरूपैः प्राणप्रीत्येकतृप्ताश्च रथमकपरा हन्तनिच्छामुकुन्दे मूर्त्नामक्षां पदानां वहसि खलु सहस्राणि सम्पूर्य विश्वं तत्प्रोत्क्रम्यापि तिष्ठन् परिमितविवरे भासि भूतं भव्यं च सर्वं परपुरुषभवान् किं च देहेन्द्रियादिष्वाभिष्णो हृद्गता त्वादमृत सुकरसं चानुभुङ्क्षे त्वमेव यत्तु त्रैलोक्यरूपं धददपि च ततो निर्गतानन्दशुद्धज्ञानात्मा वर्तसे तव खलु महिमा सोऽपितावन् किमन्यत् स्तोकस्ते भागयेवाखिलभुवनतया दृश्यते त्र्यंशकल्पं भूयिष्ठं सान्द्रमोदात्मकमुपरि ततो भाति तस्मै नमस्ते अव्यक्तं ते स्वरूपं। धुरधिगमतमं तत्तु शुद्धैकसत्वं व्यक्तं चाप्येतदेव स्फुटममृतरसाम्भोदिकल्लोलतुल्यं सर्वोत्कृष्टामभीष्टां तदिह गुणरसेनैव चित्तं हरं ते मूर्तिं ते संश्रयेऽहम् पवनपुरपते पाहि मां कृष्णरोगात् महिमा अनु तम्बद्व दशकं समाप्तं नारायण नारायण गोविन्द श्रीमन्नारायण नारायण गोविन्द नारायण नारायण गोविन्द लक्ष्मीनारायण नारायण गोविन्द